श्रीरामपट्टाभिषेकः सर्गः। शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतोज्येष्ठं रामं सत्यपराक्रमं। पूजिता मामिका माता दत्तं राज्यमिदं मम, तद्ददामि पुनस्तुभ्यं यथा त्वम् अददा मम। धुरमेकाकिनान्यस्तां वृषभेन बलीयसा, किशोरीव गुरुं भारं न वोढुम् अहमुत्सहे। वारिवेगेन महता भिन्नस्येतुरिवक्षरन्, दुर्बन्धनमिदं मन्ये राज्यचित्रमसंवृतं। गदिं खरैवाश्वस्य हंसस्येव च वायसः, नान्वेतुमुत्सहे राम तव मार्गमरिन्दम। यथाचारोपितो वृक्षो जातश्चान्तर्निवेशने, महान् च सुदुरारोहो महास्कन्धप्रशाखवान्। शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन्, तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते। एषोपमा महाबाहो त्वमर्थं वेत्तुमर्हसि, यद्यस्मान्मनुजेन्द्रत्वं भक्तान् भृत्यान् न शाधिः। जगदध्याभिषिक्तं त्वाम् अनुपश्यतु सर्वतः, प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसं। तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः, मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव। यावदावर्तते चक्रं यावती च वसुन्धरा, तावत्त्वमिह सर्वस्य स्वामित्वम् अनुवर्तय। भरतस्य वच श्रुत्वा रामः परपुरञ्जयः, तथेति प्रतिजग्राह निशसादासने शुभे। ततः शत्रुघ्नवचनात् निपुणाः श्मश्रुवर्धकाः, सुखहस्ताः सुशीघ्राश्च राघवं पर्युपासत। पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले, सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे। विशोधितझटस्नातः चित्रमाल्यानुलेपनः, महार्हवसनो रामः तस्थौ तत्र श्रियाज्वलन्। प्रतिकर्म च रामस्य कारयामास वीर्यवान्, लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः। प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः, आत्मनैव तदा चक्रुः मनस्विन्यो मनोहरम्। ततो वानरपत्नीनां सर्वासामेव शोभनं, चकार यत्नात् कौसल्या प्रकृष्टा पुत्रलालसा। ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः, योजयित्वाभिचक्राम रथं सर्वाङ्गशोभनम्। अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमम्, आरुरोह महाबाहु रामः सत्यपराक्रमः। सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युतिः, स्नातौ दिव्यनिभैर्वस्त्रैः जग्मतुः शुभकुण्डलौ। वराभरणसम्पन्ना ययुस्ताः शुभकुण्डलाः, सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुकाः। अयोध्यायां तु सचिवा राज्ञो दशरथस्य ये, पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत्। अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः, मन्त्रयन् रामवृद्ध्यर्थं वृद्ध्यर्थं नगरस्य च सर्वमेवाभिषेकार्थं। जयार्हस्य महात्मनः कर्तुमर्हसि रामस्य, यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं। नगरान् निर्ययुस्तूर्णं रामदर्शनबुद्धयः, हरियुक्तं सहस्राक्षो रथमिन्द्रैवानघः। प्रययौ रथमास्ताय रामो नगरमुत्तमम्, जग्रागभरतो रश्मीन् शत्रुघ्नच्छत्रमादते। लक्ष्मणो व्यजनं तस्य मूर्ध्नि सम्पर्यवीजयत्, श्वेतं च वालव्यजनं जग्रागपुरतस्थितः। अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः, ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः। स्तूयमानस्य रामस्य
शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयं नाम कुञ्जरं पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवगर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनां च निस्वनैः प्रययौ पुरुषव्याघ्रः तां पुरीं हर्म्यमालिनीं ददृशुस्ते समायान्तं राघवं सपुरःसरं विराजमानं वपुषा रथेनातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामः नक्षत्रैरिव चन्द्रमाः स पुरोगामिभिस्तूर्यैः तालस्वस्तिकपाणिभिः प्रव्याघरद्भिर्मुदितैः मङ्गलानि ययौ वृतः अक्षतं जातरूपं च गावः कन्यास्तथा द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसाणां च तद्बलम् विभीषणस्य संयोगम् आचचक्षे च मन्त्रिणां श्रुत्वा तु विस्मयं जग्मुः अयोध्यापुरवासिनः द्युतिमान्ये ददाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णाम् अयोध्यां प्रविवेशः ततो हि अभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाद्युषितं रम्यम् आससाद पितुर्गृहम् अथाब्रवीद्राजपुत्रो भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीम् अभिवादय यच्च मद्भवनं श्रेष्ठं साशोकवणिकं महत् मुक्ता वैढूर्यसङ्कीर्णं सुग्रीवाय निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयम् ततस्तैलप्रदीपांश्च पर्यङ्गास्तरणानि च गृहीत्वा विविशुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं च सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुत वानराः एवमुक्ता महात्मानो वानरा वारणोपमाः उत्पेतुर्गगनं शीघ्रं गरुडानिलशीघ्रगाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋषभश्चैव कलशान् जलपूर्णानथानयन् नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं ऋषभो दक्षिणात्तोयम् आजहारमहार्णवात् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं गवयः पश्चिमात्तोयम् आजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रं गरुडानिलविक्रमः आजहारसधर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैः आनीतं प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सहसीतं न्यवेशयत्
वसिष्ठो वामदेवश्च जापालिरथ काश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यसिञ्जन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा अभ्यसिञ्जन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा। जय बोलो राजाधिराज रामचंद्र भगवान की जय। ऋद्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्यषिञ्चन्स्ते सम्प्रकृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च संघतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन मनुस्तं दीप्तितेजसं तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋद्विग्भिर्भूषणैश्चैव समयोक्ष्यत राघवः छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुरुदेवगन्धर्वाननृतुश्चाप्सरोगणाः अभिषेके तदर्घस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवो राघवोत्सवे सहस्रशतमश्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्घाणि च राघवः अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजं दिव्यां प्रायच्छन्मनुजर्षभः वैदूर्यमणिचित्रे च चन्द्ररश्मिविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गते ददौ मणिप्रवरजुष्टं च मुक्ताहारमणुत्तमं सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठात् हारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी तेजो धृतिर्यशोदाक्ष्यं सामर्थ्यं विनयोनयः पौरुषं विक्रमो बुद्धिः यस्मिन्नेतानि नित्यदा ददौ सा वायुपुत्राय तं हारम् असिते क्षणां हनूमान्स्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुचय गौरेण श्वेताभ्रेण यथाचलः ततो द्विविधमैन्दाभ्यां नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्वे वानरवृद्धाश्च ये चाज्ञे वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्वे वानरमुख्याश्च रामेनाक्लिष्टकर्मणा यथार्हं पूजिताः सर्वे कामैरत्नैश्च पुष्कलैः प्रकृष्टमनसः सर्वे जग्मुरेव यथागतं नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टा पार्थिवेन्द्रेण किष्किन्धाम् अभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं विभीषणोऽपि धर्मात्मा
सगतैर्नैरतर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः स राज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारो रराज परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठधर्मज्ञमया सहेमां गां पूर्वराजाद्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृताय तां यौवराज्ये धुरं उद्वहस्व सर्वात्मना पर्यणुनीयमानो यदा न सौमित्रिरुपैति योगं नियुज्यमानोऽपि च यौवराज्ये तदो अभ्यषिञ्चत् भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैः अयजत् पार्थिवात्मजः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधानाजग्रे सदश्वान् भूरि दक्षिणान् आजानुलम्बभागुः स महास्कन्धप्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः स सुहृज्ञातिबान्धवैः न पर्यदेवन् विधवा न च व्यालकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवन् लोको नानर्थः कञ्चिदस्पृशत् न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानाम् अभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति रामो रामो राम इति प्रजानाम् अभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलाः तरवस्कन्धविस्तृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्या शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टा स्वैरेव कर्मभिः आसन् प्रजाधर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतम् यः पठेत् शृणुयान् लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपोञ्चाप्यधितिष्ठति राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेन च कैकेयी जीवपुत्रास्तथा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुष्य विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यम् आर्षं वाल्मीकिना कृतं श्रद्दधानो जितक्रोधो दुर्गाण्यतितरत्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिगराघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वतां विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा
प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पटं चेमम् इतिहासं पुरातनं सर्वपापैः प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणः प्रभुः साक्षाद् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुवि चार्थसिद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुवि चार्थसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं शुभं च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमृद्धिकामैः आयुष्यम् आरोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं शुभं च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमृद्धिकामैः एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरद विस्रब्धं बलं विष्णोः प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितां ऋषिणा कृतां लेखयन्ति गचनराः तेषां वासस्त्रिविष्टपे एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरद विस्रब्धं बलं विष्णोः प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रगणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितां ऋषिणा कृतां लेखयन्ति गचनराः तेषां वासस्त्रिविष्टपे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे श्रीरामपट्टाभिषेको नाम 31-उत्तरशततमः सर्गः। आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराज राजाय रामभद्राय मङ्गलम्। मङ्गलं कोसलेन्द्राय महनीयगुणाब्धये चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम्।